श्रीघटिकाचल हनुमत्स्तोत्रम् शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च
सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं
कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं
पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः। तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः। तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं। पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः। तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा
पर्वताग्रे च संस्थितं वाञ्छं तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देऽहमितविक्रमं पद्मरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। इति श्री घटिकाचल हनुमान स्तोत्रम्। श्री हनुमद्देवार्पणमस्तु। ओम श्री हनुमद्देवाय नमः।